पूर्वे साध्याः शान्ति देवाः अद्भ्यः संवृतः पृथिव्यैरसात् विश्वकर्मणः समवर्तताग्रे पुष्पविदरूपमेति तन्मर्तस्य देवत्वमाजानमग्रे वेदाहमेतं पुरुकं महान्तमादित्यवर्णं तमसः परस्तात् तमेव विदित्वा मृत्युमेति नान्यः पन्था विद्यते यनाय प्रजापति चरति गते अनन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरास्तस्मिन् हतस्वरूपनानि विश्वजो देवेभ्य आतपतिजो देवानां पुरोहितः पूर्वजो देवेभ्यो जातो नमो रुचाय ब्राह्मणे रुचं ब्राह्मन् जनयन्तो देवा अग्रे तदपूर्वन्न स्वस्यैवं ब्राह्मणो विजातस्य देवा असन्वसे श्रेष्ठते